হনুমানজির এই অলৌকিক মন্ত্র নিয়মিত জপ করলে ব্যক্তি তার সমস্ত নেতিবাচকতা, বাধা এবং চ্যালেঞ্জ থেকে সুরক্ষা অর্জন করে। ব্যক্তির মধ্যে সাহস গড়ে ওঠে। এই মন্ত্রটি নিয়মিত জপ করলে ব্যক্তি সমস্ত বাধা অতিক্রম করে তার কাঙ্ক্ষিত লক্ষ্য অর্জন করতে পারে এবং এই মন্ত্রটি নিয়মিত জপ করলে নেতিবাচক প্রভাব দূর হয়ে যায়, সমস্ত রোগ নির্মূল হয়, ব্যক্তি ঐশ্বরিক আশীর্বাদে আভ্যন্তরীণ শান্তি অর্জন করেন। এই মন্ত্রটি ভগবান হনুমানের আশীর্বাদ, করুণা আকর্ষণ করে বলে বিশ্বাস করা হয়, যিনি তার ভক্তি, শক্তি এবং অটল আনুগত্যের জন্য পরিচিত। তাহলে চলুন হনুমানজির এই অলৌকিক মন্ত্রটি আমরা জপ করি। ওম নমো হনুমতে রুদ্রাবতারায় বিশ্বরূপায় অমিত বিক্রমায় প্রকট পরাক্রমায় महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय। महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा। ॐ नमो हनुमते रुद्रावताराय विश्वरूपाय अमितविक्रमाय प्रकटपराक्रमाय महाबलाय सूर्यकोटिसम्प्रभाय रामदूताय स्वाहा।